न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति। श्रूयते वा? आम् श्रूयते। नमस्ते। नमस्ते। किञ्चिदिव पुनरावर्तनं कृत्वा अग्रे गच्छामः। अकारान्तः पुल्लिङ्गः रामशब्दस्य प्रक्रियायाः अध्ययनं कुर्वन्तः तत्र रमन्ते योगिनः यस्मिन् इति रामः इति अस्माभिः अधीतम्। तत्र राम डिस्टर्बेन्स् बहु अस्ति अद्य। आडियो मध्ये डिस्टर्बेन्स् अस्ति वा? इदानीं नास्ति। इदानीं नास्ति। बहु डिस्टर्बेन्स् अस्ति अद्य। अस्ति अस्ति अस्ति। अत्र नास्ति। राम इत्यस्य कृत्तदितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा। तत्र प्रथमाभक्तेः एकवचनविवक्षायां सु इति प्रत्ययः आगच्छति। तदनन्तरम् उपदेशे अजनुनासिक इत् तस्य लोपः इत्यनेन सकारः। अनन्तरं सकारस्य सकारस्य ऋत्वे कृते ससजुषोरुः इति सकारस्य ऋत्वं। तदनन्तरम् उपदेशे अजनुनासिक इत् तस्य लोपः इति रेफः।
तदनन्तरं रामः खरवसानयोर्विसर्जनीयः इत्यनेन रामः इति रूपसिद्धिः। प्रथमाविभक्तौ द्विवचनविवक्षायां राम राम इति स्थिते राम स्वरूपाणाम् एकशेष एकविभक्तौ इति एकशेषः सु औ जस् इति औ प्रत्यये कृते प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घे प्राप्ते नादिचि इति निषेधः वृद्धिरेचि तदनन्तरं वृद्धिरेचि इति वृद्धिः। एवं राम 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 इति बहुवचनविवक्षायां प्रथमाविभक्तौ जस् इति प्रत्यये कृते स्वरूपाणाम् एकशेष एकविभक्तौ इति एकशेषः जस् प्रत्ययः तदनन्तरं जस् मध्ये चुटु तस्य लोपः चुटु इत्युक्ते प्रत्ययाद्यौ चकार टवर्गौ स्तः जस् इति चकारः प्रत्ययादि चकारः तस्य चकारस्य इत्संज्ञायां तस्य लोपः इत्यनेन लोपः तदनन्तरं राम जस् इति स्थिते रामासिति प्रथमयोः पूर्वसवर्णः इति मकारोत्तर आकारः अस्ति तस्य दीर्घः अनन्तरं सकारस्य ऋत्वे कृते रामाः खरवसानयोर्विसर्जनीयः इति रामाः। एवं संबोधनप्रथमाविभक्ति एकवचनविवक्षायां संबोधने संबुद्धिसंज्ञः सु इत्यस्य राम सु इत्यस्य संबुद्धिसंज्ञा अस्ति। एकवचनं संबुद्धिः इत्यनेन सूत्रेण राम इत्यस्य अंगसंज्ञा अस्ति। अंगसंज्ञा यदा भवति हे राम सु इत्यत्र हे राम इत्यस्य अंगसंज्ञा अस्ति। यस्मात् प्रत्ययविधिस्तदादि प्रत्ययङ्गम् यः प्रत्ययः यस्मात् विधीयते तदादि शब्दस्वरूपम् तस्मिन् प्रत्यये परे अंगसंज्ञं स्यात् इति अस्माभिः अधीतं। तदनन्तरं हे राम येङ् ह्रस्वात् सम्बुद्धेः येङन्तात् ह्रस्वान्ताच्चाङ्गात् हल् लुप्यते। तत्र सकारः हल् अस्ति तस्य लोपः भवति। हे राम इत्येव स्थितिः। अत्र हे राम इदानीम् अत्र एकः प्रश्नः। हे राम सु इति अस्ति येङ् ह्रस्वात् सम्बुद्धेः इति सकारलोपः। येङ् ह्रस्वात् सम्बुद्धेः इति सूत्रार्थः कः? येङन्तात् ह्रस्वान्ताच्च अङ्गात् हल्लुप्यते इति अस्ति। इदानीं हे राम इत्यत्र हे रामसु इत्यत्र सकारस्य लोपः येङ् ह्रस्वात् सम्बुद्धेः इत्यनेन। इदानीं केन कारणेन लोपः? हलन्त्यम् न येङ् ह्रस्वात् सम्बुद्धेः इति सकारलोपः
हलन्त्यम् इत्यनेन न इदानीं न सकार हल हल अन्तत् उत्तरं सम्यक् नास्ति हे राम सु इत्यत्र सु इत्यस्य सम्बुद्धिसंज्ञा अस्ति राम इत्यस्य अङ्गसंज्ञा अस्ति येङ् ह्रस्वात् सम्बुद्धेः इत्युक्ते येङन्तात् ह्रस्वान्तात् अङ्गात् हल् लुप्यते इति सूत्रार्थः इदानीं येङन्तात् ह्रस्वात् अङ्गात् हल् लुप्यते सकारः हल् सकारस्य लोपः अभवत् तत्तु जानीमः किमर्थम् अभवत् केन कारणेन ह्रस्वन्तात् हल ह्रस्वन्तात् अङ्गात् ह्रस्वान्तात् अङ्गात् हल हल कुत्र अस्ति ह्रस्वान्तः कृष्ण कृष्ण अस्ति राम इति शब्दः राम मकारोत्तर अकारः ह्रस्वः मकारोत्तर अकारः ह्रस्वः अतः ह्रस्वान्तात् राम इति अङ्गम् राम इति अङ्गम् अङ्गम् मकारोत्तर अकारः ह्रस्वः येङ् ह्रस्वात् सम्बुद्धेः इति सूत्रे येङ् अत्र कार्यं नास्ति येङ् ह्रस्वात् अङ्गात् सम्बुद्धेः केवलं तत् कार्यं करोति अस्तु समीचीनं ह्रस्वान्तात् अत्र राम इत्यत्र ह्रस्वान्तत्वात् एव लोपः तद् विशेषेण अस्माभिः ज्ञातव्यम् अत्र येङन्तत्वं किमपि नास्ति येङन्तत्वम् अस्मिन् शब्दे रामशब्दे येङन्तत्वं नास्ति अस्तु अग्रिमसूत्रम् अमीपूर्वः तत्र राम अम् इति अस्ति सुऔजस् अम् औक्षस् अम् तत्र अम् अस्ति राम अम् इति स्थिते अमीपूर्वः इत्यनेन पूर्वरूपः तत्तु सुलभमस्ति अनन्तरं राम औट् इति अस्ति टकारस्य इत्संज्ञायां हलन्त्यम् इत्यनेन इत्संज्ञायां तस्य लोपः तदनन्तरं राम औ रामौ वृद्धिरेचि राम शस् इति यदा आगच्छति तदा नूतनसूत्रं लशक्वतद्दिते इति सूत्रं कार्यं करोति लशकु अतद्दिते इति पदच्छेदः अतद्दिते तद्दितवर्जाः तद्दितवर्जप्रत्ययाद्याः इत्युक्ते अतद्दिताः तद्दितप्रत्ययाः न भवेयुः एते अत्र सुप्रत्ययाः न तु तद्दितप्रत्ययाः तद्दितवर्जप्रत्ययाद्याः लशक वर्गाः इतः स्युः अत्र ल नास्ति श अस्ति कवर्गः नास्ति शस् इत्यत्र शकारः अस्ति एवं प्रत्ययादिशकारः सः अत्र तद्दितप्रत्ययः सः न सुप्रत्ययः अतः लक्षणसमन्वये कृते अत्र शसः शकारस्य इत्संज्ञा एवं शकारस्य इत्संज्ञा कृते तस्य लोपः इत्यनेन लोपे कृते राम अस् इति स्थिते राम अस् इति स्थिते किं भवति रामास् प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घे प्राप्ते रामास् इति भवति तदनन्तरं तस्मात् शसो नः पुंसि इति सूत्रं कार्यं कृत्वा कृतपूर्वसवर्णदीर्घात् शसः सकारस्य नः स्यात् यदि पुंसि एव इत्युक्ते पुल्लिङ्गे एव अतः
शसः शकारस्य किं भवति नकारः शसः सकारस्य नकारः रामास् इत्यत्र सकारः अन्तिमसकारस्य नकारः रामान् इति भवति एतावत् पर्यन्तम् अस्माभिः अधीतम् इदानीम् अग्रे गच्छामः अग्रिमसूत्रं विद्यते अट्कुप्वाङ् नुम् व्यवायुपि इति सूत्रम् एतत् किञ्चित् इदानीं सर्वे तत्र अष्टाध्यायी मध्ये अष्टमाध्यायस्य चतुर्थपादस्य प्रथमसूत्रं स्वीकुर्वन्तु अष्टाध्यायी मध्ये तत्र सूत्रं किं विद्यते तत्र अष्टमाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रम् रसाभ्यां नोण समानपदे रसाभ्यां नोण समानपदे इति सूत्रमस्ति रसाभ्यां नोण समानपदे इति सूत्रे इति सूत्रं किं करोति इति अस्माभिः प्रथमम् अध्येतव्यम् इदानीम् अष्टमाध्यायस्य चतुर्थपादे 841 तः अन्तिमसूत्रपर्यन्तं न तु अन्तिमसूत्रपर्यन्तं प्रायः तत्र नत्वप्रकरणं प्रायः तत्र विद्यते नत्वप्रकरणं कुत्र कुत्र नत्वं टठडड मूर्धन्य नकारः अत्र नत्वस्य निमित्तं किम् निमित्तं रस अत्र पाणिनिः वदति यदि समानपदे इत्युक्ते समानपदे अखण्डपदे खण्डपदम् अखण्डपदम् इत्येव समानपदम् इति उच्यते समानपदं नाम किम् अखण्डपदम् इदानीं सीतायाः पतिः सीतापतिः इति अखण्डपदं नास्ति यतोहि समस्तपदे पूर्वपदमस्ति उत्तरपदमस्ति एवं सीतापति इत्यत्र सीता इति एकं पदं पति इति अपरं पदम् अतः सीतापतिः रघुनाथः रमानाथः एतादृश शब्दाः खण्डशब्दाः अखण्डशब्दाः न खण्डशब्दाः इत्युक्ते अस्य अस्माभिः खण्डं कर्तुं शक्यते अतः ते खण्डशब्दाः यस्य खण्डं न कर्तुं शक्यते रामान् इत्यत्र पदत्वेन इदानीं रामान् इत्यत्र प्रकृतिः अस्ति पदमस्ति प्रकृतिः अस्ति प्रत्ययः अस्ति अखण्डशब्दः इदानीं रसाभ्यां नोण समानपदे इत्यत्र समानपदे इति पदस्य अर्थम् अस्माभिः गृहीतम् यदि समानपदे रश रेफः अस्ति शकारः अस्ति रेफशकारात् परस्य इत्युक्ते साक्षात् परस्य मध्ये किञ्चित् कश्चित् व्यवधानं न स्यात् रेफशकारयोः अनन्तरं यदि नकारः इत्युक्ते तालव्य दन्त्यनकारः यदि अस्ति तस्य स्थाने मूर्धन्य नकारः भवति रश रशाभ्यां रेफशकाराभ्यां साक्षात् परस्य इमीडियट नेक्स्ट यदि नकारः अस्ति चेत् तस्य नकारः भवति इति सूत्रार्थः
तत्तु प्रथमसूत्रं रसाभ्यां नोणः समानपदे अस्य सूत्रस्य उदाहरणं रसाभ्यां नोणः समानपदे इत्यस्य सूत्रस्य उदाहरणम् इदानीं चतुर्नाम् इति अस्ति चतुर्नाम् चतुर्नाम् इत्यत्र एकम् उदाहरणं वदामि एतद् रफ् एव चतुर्नाम् इत्यत्र च तुर् इदानीं स्क्रीन् मध्ये पश्यतु अहम् अधः टैप् कृतवान् च तुर्नाम् इदानीं रेफात् साक्षात् परस्य नकारः अस्ति रेफवर्णात् साक्षात् परस्य नकारः अस्ति इदानीं किं भवति अस्य नकारस्य नत्वं भवति अस्य नकारस्य नत्वं भवति एवं किं जातं च तुर् चतुर्णाम् चतुर्णाम् इति भवति चतुर्णाम् इति भवति रसाभ्यां नोणः समानपदे इत्यस्य सूत्रस्य अयमेव अर्थः यदि अखण्डपदः अस्ति यदि रेफशकाराभ्यां साक्षात् परवर्णः यदि दन्त्यनकारः अस्ति सः नकारः नत्वेन परिवर्तितः भवति इति सूत्रार्थः इदानीम् अग्रिमसूत्रं किं करोति इदानीम् अस्माकं संस्कृतभाषायां सर्वत्र एतादृशस्थितिः न भवति कदाचित् मध्ये रेफ नकारयोः मध्ये केचन वर्णाः सम्भवन्ति तदा का गतिः नत्वं कर्तव्यं वा नत्वमेव कर्तव्यं वा का गतिः इति प्रश्ने कृते अग्रिमसूत्रम् आगच्छति अष्टमाध्यायस्य चतुर्थपादस्य द्वितीयं सूत्रम् अट् कुप् वाङ् नुम् व्यवायेपि इति सूत्रं कार्यं करोति अत्र कति पदानि सन्ति अट् अत्र अट्कुप्वाङ्नुं व्यवाये अपि इति पदद्वयम् एव अस्ति परन्तु अत्र समासः एवम् अस्ति अट् कु अट् च कुश्च पुश्च आङ् च नुं च अट्कुप्वाङ् नुमः तैः व्यवायः व्यवायः नाम व्यवधानं सेपरेटेड तैः व्यवायः अट्कुप्वाङ्नुं तैः व्यवायः यदि अस्ति चेदपि नकारस्य नत्वं भवति इति सूत्रार्थः अतः रसाभ्यां नोण समानपदे इति सम्पूर्णं सूत्रम् अत्र अनुवर्तते इदानीं सूत्रार्थः किं सम्पन्नः अट् कवर्गः कु इत्यस्य कवर्गः पवर्गः आङ् नुम् एतैः यदि व्यवायः व्यवधानम् अस्ति चेत् तदा
रेफशकाराभ्यां परस्य स्थितस्य नकारस्य नत्वं स्यात् नत्वं भवति परन्तु समानपदे भवति समानपदे एव भवति यदि नकारः निमित्तनकारः यदि निमित्त रेफशकारः नकार रेफश निमित्तं नाम किं निमित्तं which are what is the nimitta for natva if refa and shatva are there then nakara becomes nakara therefore refa shatva refa shatvau निमित्तौ स्तः कदाचित् ऋकारः अपि योजयितुं शक्यते एवं ऋकारः रेफः शकारः एते त्रयः वर्णाः एव नत्वनिमित्तकवर्णाः इदानीम् अस्य सूत्रस्य अर्थे पुनः आगच्छामः अट् कुप् वाङ् नुम् व्यवायेपि एतैः इत्युक्ते रेफ नकारयोर्मध्ये अट् वर्णः भवति अट् भवितुमर्हति अट् वर्णः कवर्गः भवितुमर्हति पवर्गः आङ् नुम् एतैः व्यस्तैः नाम बीइंग सेपरेटेड यथा संभवं मिलितैः इदानीम् अस्माकं प्रश्नः भवितुमर्हति सर्वे वर्णाः भवितव्यं वा रेफ नकारयोः अट् अपि भवितव्यं कवर्गोऽपि भवितव्यं पवर्गोऽपि भवितव्यम् आङ् अपि भवितव्यं नुम् अपि भवितव्यम् इति कश्चन नियमः अस्ति वा इत्युक्ते पाणिनिः स्वयमेव वदति यथा संभवं मिलितैः how much any one also if they are there यदि एतेषु एकः अपि वर्णः भवति यथा संभवं व्यवधानं भवति चेदपि रसाभ्यां परस्य रेफशकाराभ्यां परस्य नस्य नः स्यात् परन्तु समानपदे एव स्यात् न तु खण्डपदे इति अस्य सूत्रस्य अर्थः इदानीम् अत्र अस्य सूत्रस्य अत्र प्रसक्तिः किमर्थम् इति अस्माभिः द्रष्टव्यम् इदानीम् अट्कुप्वाङ् नुम् व्यवायेपि इत्यत्र उदाहरणं पश्यामः अट् इत्यत्र इदानीं करणम् इति अस्ति इदानीम् अहं प्रश्नं पृच्छामि करणम् इत्यत्र अहं यं पृच्छामि सः वा सा एव वदेत् इति प्रार्थना अत्र अट् करणम् इति अस्ति करणम् इत्यत्र निमित्तः कः सुब्रह्मण्य महोदय करणम् इत्यत्र निमित्तवर्णः कः इदानीं नत्वनिमित्तवर्णौ वर्णाः के नत्वनिमित्तवर्णाः निमित्तं नाम किम् निमित्तं नाम यदि एते वर्णाः भवन्ति तदा एव नत्वं भवति इति तादृश वर्णः एव निमित्तवर्णः रसाभ्यां नोण समानपदे इत्यत्र निमित्तवर्णः कः समीचीनं बहु समीचीनं र श इत्येव निमित्तवर्णौ इदानीं अत्र ऋकारः अपि यदि योजयितुं शक्यते चेत् निमित्तवर्णाः त्रयः एव अत्र करणम् इति उदाहरणे इदानीं वदतु निमित्तवर्णः कः निमित्तवर्णः र रेफः इदानीं रेफस्य साक्षात्
परत्वं नकारः अस्ति वा? इदानीं नकारः अस्ति अत्र हा, नकारः टाट मूर्धन्यनकारः अस्ति, मूर्धन्यनकारः अस्ति तत्तु अन्तिमरूपं तत्। इदानीम् अत्र पश्यतु, क रेफ तदनन्तरं कः वर्णः अस्ति? न अस्ति न म कर्णं, दट् कर्णम् इति अस्ति। कर्णं अकारः अस्ति अकारः अस्ति, समीचीनम्, अकारः अस्ति। अकारः इदानीं पश्यतु, अकारः अस्ति। यदि अकारः नास्ति चेत् कर्णं कर्णम् इत्यत्र कर्णम् इति भवति। तदपि तद् एतत् सूत्रस्य उदाहरणं न, रसाभ्यां नोणः इति सूत्रस्य उदाहरणम्। हा, इदानीम् अत्र वदतु महोदय, क रेफात् परस्य अकारः तदनन्तरं नकारः। इदानीं नत्वम् अस्माभिः कर्तव्यं वा न वा? यदि नत्वं कर्तव्यं, केन कारणेन कर्तव्यम् इत्येव वक्तव्यम्। मध्ये व्यवधानमस्ति, अतः अहं पृच्छामि। मध्ये अकारः अस्ति, बट् अत्र अट् वर्ण अट् प्रत्याहारमध्ये एव अस्ति। अकारः अट्वर्णः वा? अट्वर्णः अट्वर्णः, अतः आतः एट् पर्यन्तम्। अत्र अकारः अट्वर्णः, अट्वर्णेषु अन्तर्भवति। अतः यद्यपि अत्र रसाभ्यां नोणसमानपदे इति साक्षात् परकत्वं नकारस्य नास्ति, तथापि अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रानुसारेण अत्र रेफात् परस्य अट् वर्णस्य व्यवधानत्वात् नकारः नत्वेन परिवर्तितः भवति, परिणमति। एवं करणम् इति रूपसिद्धिः भवति। एवमेव हरणम् इत्यत्रापि गिरीणाम् इत्यत्रापि भवति। इदानीं कवर्गस्य उदाहरणम्। इदानीम् अत्र पश्यतु, इदानीम् अर्क इति अस्ति। हाँ, इदानीं पश्यतु, रेफः क अर्के अर्केन इति अस्ति। इदानीं निमित्तः। इदानीम् अहं पृच्छामि, शारदा भगिनी अस्ति वा? शारदा भगिनी अस्ति वा? शारदा भगिनी अस्ति वा? अस्तु, इदानीं सुजाता भगिनी अस्ति वा? आं जी अस्मि। हाँ, इदानीं श्रूयते वा? श्रूयते, सम्यक् श्रूयते। इदानीं आं जी। निमित्तवर्णः अर्केन इत्यत्र निमित्तवर्णः कः? रेफः। अस्तु, इदानीं रेफ नकारयोर्मध्ये कति वर्णाः? कवर्गः अस्ति। वर्णद्वयमस्ति, एकं कवर्गः, अन्यत् अट्वर्णः। अट्वर्णः। इदानीं एकारः अट्वर्णः।
इदानीं सूत्रार्थः किं वदति अट्कुप्वाङ् सूत्रार्थम् एकवारं पठतु मूलात् वाङ् नुं व्यवाये अपि दशाभ्यां लोनः व्यवाये अपि इत्यत्र अपि इति शब्दस्य अत्र अर्थः यथासम्भवं मिलितैः इत्युक्ते अत्र कोऽपि क्रमः नास्ति प्रथमम् अट्वर्गः अट्वर्णः भवेत् अनन्तरं कवर्गः भवेत् अनन्तरं पवर्गः भवेत् इत्यादि क्रमः नास्ति यथासम्भवं मिलितैः यथासम्भवं यः कोऽपि क्रमः भवितुमर्हति अनन्तरं तत्र सर्वे वर्णाः व्यवधानत्वरूपेण अत्र निर्दिष्टाः सर्वे वर्णाः भवेयुः इति नियमः नास्ति इदानीं प्रथम उदाहरणे करणम् इति उदाहरणे एकः एव अट्वर्णः व्यवधानत्वेन आसीत् अत्र अर्केण इत्यत्र द्वौ वर्णौ स्तः तत्रापि प्रथमः वर्णः कवर्गः द्वितीयः अट्वर्णः यथासम्भवं मिलितैः इत्यस्य अयमेव उदाहरणम् अत्र कवर्गो वा भवेत् पवर्गो वा भवेत् एते वर्णाः भवेयुः इति तत्र परिगणनं कृतं पाणिनिना यदि रेफ षत्व ऋकार नकारयोः इत्युक्ते निमित्त नकारयोर्मध्ये निमित्तवर्ण नकारवर्णयोर्मध्ये यदि व्यवधानमस्ति चेत् तर्हि एते वर्णाः एव भवेयुः इति पाणिनिः नियमं कृतवान् अट्कुप्वाङ्नुं व्यवायेपि एतद् सम्यक् रीत्या स्मर्तव्यम् इदानीम् अहम् एकं सामान्यप्रश्नं पृच्छामि तद् सर्वे जानन्ति रामेण इति अस्ति अस्तु तृतीया विभक्तौ यदा प्रविशामः तदा एव पृच्छामि अस्तु इदानीम् अत्र एवमेव भवतु मूर्खाणाम् इति अस्ति अत्र म उ ख रेफ ख वर्णः अस्ति तदनन्तरम् अकारः अस्ति आकारः अस्ति तदनन्तरं नकारः एवं उत्तमः प्रश्नः इदानीम् अहमेकं मूर्खाणाम् इत्यत्र पुनः लिखामि अत्र पश्यन्तु इदानीं मूर्खाणाम् इत्यत्र पश्यन्तु रेफ नकारयोर्मध्ये ख आ इति अस्ति इदानीं ख वर्णः कवर्गः आ इति वर्णः कुत्र आगच्छति महादेवन महोदय अस्माकं लिस्ट् मध्ये अट्वर्णः अस्ति वा अट्वर्णः तत्र माहेश्वरसूत्रेषु अकार तत्र आकारः नास्ति अट्वर्णेषु अट् प्रत्याहारे हयवरट् इति अस्ति आकारः नास्ति अकारस्य सवर्णः आकारः केन सूत्रेण अत्र सवर्णः
गृह्यते अणुदित्सवर्णस्य च प्रत्ययः अणुदित्सवर्णस्य च प्रत्ययः ओके अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रं किं वदति अने उदित् नाम वदतु अण् अण् इति प्रत्याहारः अ इ उ ऋ अ इ उ उदित् नाम कुवर्गः उकारः इत् कुवर्गः चुवर्गः अस्तु ये सर्वे उदित् सवर्णस्य च अस्तु तो सवर्णाः के अकारस्य सवर्णाः आ प्लुत आ इत्यादि केन सूत्रेण अष्टादशभेदः केन सूत्रेण तुल्यास्य प्रयत्नं सवर्णम् इत्यनेन तुल्यास्य प्रयत्नं सवर्णम् इत्यनेन अस्तु इत्यनेन उदित् नाम कवर्गस्य का था गा धा सर्वं ज्ञातम् इदानीम् अग्रे एकः अंशः त्यक्तः अणुदित् सवर्णस्य च अप्रत्ययः इति अस्ति अप्रत्ययः इत्यस्य अविधीयमानस्य सवर्णग्रहणं अत्र अस्माभिः अकारस्य सवर्णः कथं गृह्यते इत्युक्ते अत्र अविधीयमानत्वम् अस्ति अत्र प्रत्ययत्वेन न विधीयते अत्र एवम् अविधीयमानः अकारः अविधीयमानः आकारः तस्य सवर्णः आकारः अस्तु सकारः कुवर्गवर्णः आकारः अकारस्य सवर्णः अप्रत्ययः अस्तु ज्ञातः समीचीनम् अस्तु अविधीयमानत्वात् अत्रापि अविधीयमानत्वात् अकारस्य सवर्णग्रहणं क्रियते एवम् आकारः अत्र अट्वर्णेषु अन्तर्भवति अतः अत्र मूर्खाणाम् इति उदाहरणमपि सङ्गच्छते अस्तु समीचीनं सम्यक् उक्तम् एवं पवर्गः दर्पेण रेफेण इति अस्ति आङ् आङ् इत्यत्र किं क्रियते अस्माभिः इत्युक्ते आङ् नाम आङ् नाम तत्र उपसर्गः आङ् उपसर्गः आङ् नुम् नाम अनुस्वारः इदानीं नुम् अनुस्वारस्य उपलक्षणं भवति इदानीं ब्रह्मणम् इति अस्ति तत्र बकारोत्तर ऋकारः अपि रेफनिमित्तकः तदनन्तरं नत्वनिमित्तकः ब ब ऋ ब्रह्मणम् इत्यत्र तत्र अनुस्वारः यदस्ति सः नुम् अत्र ब्रह्मणं त्रिम्हणम् इत्यत्र नुम् नुमः स्थाने अनुस्वारः कदाचित् नुम् एव भवति अहं तस्य उदाहरणं न स्मरामि परन्तु ब्रह्मणम् इत्यत्र नुम्
नुमः स्थाने अनुस्वारः अस्ति एवं नुम् इत्यस्य उपलक्षणं नुमः स्थाने आगतः अनुस्वारः नो चेत् नुम् एव अत्र स्वीकर्तव्यं भवति। एवं एतेषु यथासम्भवं मिलितैः किं भवति नकारस्य नत्वं भवति इति अस्माभिः अधीतम्। इदानीं पुनः रामशब्दस्य परतः रामशब्दं प्रति गच्छामः। अत्र किम् अस्ति इति पश्यामः। नेक्स्ट टाइम फोन ला कनेक्ट பண்ணிக்கோ इदानीं रामशब्दस्य அது போட்டு நம்ம இது ரோம்பா மைக்ரோஃபோன் பேச முடியும் அதை மாட்டிட்டு இருக்கேன். इदानीं रामान् इति रूपं पश्यतु। रेफ आकारः मकारः आकारः नकारः। इदानीं पश्यामः। इदानीम् अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रस्य प्रवृत्तिः अत्र भवति वा? प्रवृत्तिः तु भवति। यत्र निमित्तः अस्ति तत्र प्रवृत्तिः भवति। इदानीं आकारः अट्वर्णः, मकारः किं भवति? मकारः पवर्गीयवर्णः, आकारः पुनः अट्वर्णः। यथासम्भवं मिलितैः, तत्र यथासम्भवं मिलितैः इति पाणिनिः एव उक्तवान्। सर्वे वर्णाः एतेषु अट् व्यवधानत्वेन परिगणितेषु वर्णेषु एव अन्तर्भवन्ति। एवम् इदानीं रामान् इत्यत्र तस्मात् शसो न पुंसि इति रूप अनन्तरं वस्तुतः किं भवितव्यं? रामान् इति नकारः भवितव्यं वस्तुतः। समीचीनं वा? सर्वे अङ्गीकुर्वन्ति वा? रामान् इत्यत्र नकारस्य दन्त्यनकारस्य स्थाने नकारः भवितव्यम्। यतोहि सर्वे all conditions of अट्कुप्वाङ्नुं व्यवायेपि are getting satisfied. It is getting satisfied. Now इदानीं किम् अग्रिमसूत्रम् आगच्छति? वस्तुतः अट्कुप्वाङ् अत एव अत्र लघुकौमुद्याम् अग्रिमसूत्रं दत्तम्। इदानीम् अट्कुप्वाङ्नुं व्यवायेपि तस्मात् शसो न पुंसि इति अनन्तरं रामान् इत्यनन्तरं तत्र नत्वे प्राप्ते when natva is when अट्कुप्वाङ्नुं व्यवायेपि झटिति आगच्छति। नकारं दृष्ट्वा अहम् एतस्य नकारस्य नत्वं करोमि इति आगत्य उपतिष्ठति। तदा पदान्तस्य इति सूत्रमागच्छति। अष्टमाध्यायस्य चतुर्थपादस्य 37तमं सूत्रम् पदान्तस्य इत्यत्र एतत् निषेधसूत्रम्। रसाभ्यां नोणसमानपदे इति अनुवृत्तिः अस्ति। नोणः तत्र न भा भू पु कमि गमि प्यायी वेपाम् इति सूत्रमस्ति। मध्ये नत्वप्रकरणे एव अस्ति। अष्टमाध्यायस्य चतुर्थपादे तस्मात् सूत्रात् नकार न इति अव्ययं स्वीक्रियते। एवं पदान्तस्य रसाभ्यां परतः नकारस्य नत्वं न स्यात्। पदान्तस्य इत्युक्ते पुसुप्तिङन्तं पदं। पदं नाम किं? व्याकरणशास्त्रे पदं नाम किं? सुप्तिङन्तं पदम्। इदानीं सुबन्तं तिङन्तं पदसंज्ञं स्यात् इति सूत्रार्थः। सुप्तिङन्तं पदम् इत्यनेन रामान् इत्यत्र सुप्रत्ययः अस्ति। राम शस्
शस्येव तत्र आन् इति परिवर्तितः अभवत् एवं सुप्रत्ययान्तत्वम् अस्ति अट् अतः पद रामान् इत्यत्र पदत्वं जातं सुबन्तं जातं सुबन्तं पद सुप्तिङन्तमेव पदं वैयाकरणानां कृते पदं नाम किं सुबन्तं तिङन्तं पदसंज्ञं स्यात् अतः रामान् इत्यत्र पदत्वे जाते पदान्तत्वे नकारः अस्ति इदानीम् एतत् सूत्रं किं वदति पदान्तस्य नस्य नत्वं न भवति इति निषेधं करोति अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रस्य प्रवृत्तिः यद्यपि भवति पदान्तस्य इति निषेधसूत्रम् आगत्य रामान् इत्यत्र आगत नकारस्य निषेधं कृत्वा रामान् इत्येव पूर्ववत् स्थापयति सर्वैः अवगतं वा अट्कुप्वाङ्नुं व्यवायेपि is the very अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रं very important सूत्रं सर्वत्र आगच्छति अस्माभिः सम्यक् रीत्या तस्य अर्थावगमनम् उदाहरणं सर्वम् अस्माभिः सम्यक् रीत्या अवगन्तव्यम् इदानीम् अग्रे गच्छामः तृतीया विभक्ति एकवचन विवक्षायां सु औजस् इति सर्वे प्रत्ययाः सन्ति इदानीं तृतीया विभक्ति एकवचन प्रत्ययः कः शारदा भगिनी वदति वा शारदा भगिनी तृतीया विभक्ति एकवचन प्रत्ययः शारदा गोपालन् श्रूयते वा श्रूयते वदतु रामन् ता टा सु औजस् अम् औट्शस् टाभ्यां बिस् एवं टा इति प्रत्ययः समीचीनं टा इत्यत्र इदानीं राम टा इति स्थिते इदानीम् अस्माकं चुटु इति सूत्रम् आगच्छति चुटु इति सूत्रं किं वदति वर्गः टवर्गः तत् इत् संख्या भवति इत् संज्ञा भवति कदा अन्तिम सकारस्य प्रत्ययाद्यौ इति अस्ति किल चुटु इति सूत्रार्थः कः प्रत्ययाद्यौ चुटु इतौ स्तः प्रत्ययाद्यौ प्रत्ययाद्यौ चुटु इतौ स्तः अतः इदानीं तकारः इति भवति तकारः आकार एव तकारः प्रत्यादिः अस्ति अतः राम आ इति स्थितिः अनन्तरं किं भवति इति पश्यामः अनन्तरं तस्य स्थितिः एवमस्ति अङ्गस्य अस्ति वा किम् अस्ति अङ्गस्य इति अग्रिमसूत्रम् अङ्गस्य इति अधिकृत्य इदानीम् अङ्गस्य इति अधिकारः आगच्छति पदान्त अङ्गस्य इति सूत्रं तद् लघुकौमुद्यां नास्ति परन्तु अग्रिमसूत्रार्थम् आवश्यकम् टाङ्गसिंहसामिनात् स्याः इति अग्रिमसूत्रम् टाङ्गसिंहसाम् इनात् स्याः अत्र पदच्छेदः सम्यक् रीत्या ज्ञातव्यम् ता ङसि ङसाम् इनात् स्याः इति अत्र कथमस्ति इत्युक्ते
तादीनां ताङ्गसिंहसामिनात् स्याः इति पदद्वयम् अतोभिस ऐस् इति सूत्रमस्ति ताङ्गसिंहसामिनात् स्याः इति सप्तमाध्यायस्य प्रथमपादस्य 12तमं सूत्रम् सर्वे कृपया स्वीकुर्वन्तु अष्टाध्याय्यां तत्र अतोभिस ऐस् इति तस्मात् पूर्वं 9th 719 इति अस्ति अतोभिस ऐस् अतोभिस ऐस् इत्यत्र अतः इति अनुवर्तते अंगस्य इति अधिक्रियते इदानीम् अदन्तात् तादीनाम् अदन्तात् तादीनाम् नो चेत् अकारान्ताद् अङ्गात् तादीनां क्रमात् इनादयः आदेशाः स्युः इदानीम् इनादयः नाम किम् ता ङसि ङसामिति त्रयः स्थानिनः सन्ति इन आत् स्याः इति त्रयः आदेशाः सन्ति तादीनाम् इनादयः आदेशाः स्युः तत्र यथासङ्ख्यम् अनुदेशसमानाम् इति यदि प्रथमस्य प्रथमं ता इत्यस्य इन आदेशः द्वितीयस्य द्वितीयं ङसि इत्यस्य आत् आदेशः ङसाम् इत्यस्य स्य आदेशः एवं ता ङसि ङसाम् इनात् स्याः अकारान्तात् अङ्गात् तादीनां क्रमात् इनादयः आदेशाः स्युः इति सूत्रार्थः इदानीं पश्यामः राम राम ता इति अस्ति ता इत्यस्य आकारः अभवत् तदनन्तरं तस्य स्थाने इन इति आदेशः राम इन इति अभवत् इदानीम् अहं प्रश्नं पृच्छामि सुब्रह्मण्य महोदय राम इन इति स्थितिः राम इन इति स्थितिः इदानीं मकारोत्तर अकारः अस्ति तदनन्तरम् इकारः अस्ति रामेण भवति कथम् आ प्लस ई आ प्लस ई ये आ प्लस ई ये केन सूत्रेण रामेण अदेन गुणः समीचीनं गुणसन्धि आद्गुणः अदेङ्गुणः इति गुणसंज्ञाविधायकं सूत्रम् आद्गुणः इति गुणसन्धिविधायकं सूत्रम् आद्गुणः अहं प्रश्न यं वा यां वा प्रश्नं पृच्छामि कृपया सः एव उत्तरं दद्यात् इदानीं सुब्रह्मण्य महोदयः आद्गुणः इति वक्तुकामः आसीत् परन्तु अदेङ्गुणः इति या कापि उक्तवती अतः सः किं कृतवान् सः अपि अदेङ्गुणः इत्येव उक्तवान् अदेङ्गुणः इति संज्ञाविधायकं सूत्रम् आद्गुणः इति विधिसूत्रम् अस्ति इदानीम् आद्गुणः इति सूत्रम् आगच्छति तर्हि रामेण इति अभवत् सुब्रह्मण्य महोदय अन्ये कृपया उत्तरं मा ददतु रामेण इति अस्ति इदानीं नकारः केन सूत्रेण रामेण इति समीचीनं रूपं वा अस्माभिः इष्टं रूपं किं रामः रामो रामेण रामेण इति अस्ति इदानीं रेफ नकारयोर्मध्ये के वर्णाः सन्ति र आ ए म ए न आ न न आ तत्र आकारः
अन्ते आकारः आगच्छति ऋन् प्लस् आ अन्तिमाकारं त्यजतु यतोहि तत् नकारात् परम् अस्ति तत् इदानीं रेफात् परम् आकारः अट्कुप्वाङ्नुं व्यवायेपि इत्यत्र आकारः कस्मिन् मध्ये अन्तर्भवति ऋ प्लस् आ ऋन् प्लस् आ द्वयम् अन्तिमनकार समीचीनं भवता यदुक्तं तत् समीचीनम् इदानीं ऋ आ म ये न आ इति उक्तं भवता तदेव भवता उक्तम् एतदेव उक्तं किल भवता इदानीम् आकारः केषु अट्कुप्वाङ्नुं व्यवायेपि इत्यस्मिन् सूत्रे परिगणितेषु वर्णेषु आकारः कुत्र अन्तर्भवति प्लस् मा मध्ये इदानीं यकारः अपि इदानीं महोदय प्लस् ऋन् मध्ये यकारः अपि समीचीनम् इदानीं इदानीं नत्वं कर्तव्यं वा न वा कर्तव्यं भवति कर्तव्यं किमित्युक्ते पदार्थस्य न पदार्थस्य न अनन्तरम् आ भवति इति कारणेन नकारः नकारः भवति एवं पदान्तत्वम् अस्ति वा न वा पदार्थत्वं नास्ति किमित्युक्ते अनन्तरम् आ अस्ति अस्तु पदान्तत्वं नास्ति परन्तु रेफ नकारयोर्मध्ये तत्र त्रयः वर्णाः सन्ति मकारः एकारः समानपदमेव सर्वं समानपदमेव अस्तु द्वितीयं कण्डीषन् समानपदत्वात् आगच्छति आकारः केषु वर्णेषु अन्तर्भवति प्लस् उम् मध्ये उम् प्लस् इन् मध्ये आकारः अट्वर्णः किल अट्कुप्वाङ्नुं व्यवायेपि इत्यस्मिन् सूत्रे परिगणितेषु आकारः अट्वर्णः एवं मकारः अट्वर्णः अपि मकारः अपि अट्वर्णः एव मकारः अट्वर्णः कुत्र पवर्गः पवर्गीयवर्णः एकारः पवर्गीयवर्णः एकारः अट् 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 वर्णः अतः यथा सम्भवं मिलितैः अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रेण अत्र नकारस्य नत्वम् इति लेखनीयम् एवं रीत्या अस्माभिः तृतीया विभक्तेः राम टा इति स्थिते तृतीया विभक्ति एकवचन विवक्षायां राम इत्यस्य कृत्तदितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञायां तदनन्तरं टा इति प्रत्यये कृते सुटु इति प्रत्ययाद्यस्य टकारस्य इत्संज्ञायां तस्य लोपः इत्यनेन लोपे कृते काङ्गसिंहसामिनात्स्याः इत्यनेन टा इत्यस्य इन इति आदेशे कृते रामेण इति आद्गुणेन गुणसन्धौ तदनन्तरम् अट्कुप्वाङ्नुं व्यवायेपि इति नत्वम् एवं रामेण इति रूपसिद्धिः राम इत्यस्मात् रामेण इति रूपसिद्धिः अभवत् वा सर्वेषाम् अर्थावगमनम् अभवत् वा अस्तु समीचीनम् अग्रे गच्छामः अग्रिमसूत्रं विद्यते सुपि च इति सुपि च इत्यत्र पदद्वयमस्ति सप्तमाध्यायस्य तृतीयपादस्य सूत्रमेतत् अतो दीर्घो ययि इति अनुवर्तते अत्र सूत्रार्थः एवमस्ति ययादौ सुपि परे अतो अङ्गस्य दीर्घः स्यात् इदानीं तृतीया विभक्ति द्विवचन विवक्षायां राम राम इति स्थिते स्वरूपाणाम् एकशेष एकविभक्तौ इति राम इति एकशेषे कृते
रामाभ्याम् इति राम इत्यस्य कृत्तदितसमासाश्च इत्यनेन प्रातिपदिकत्वे प्राप्ते तदनन्तरं भ्याम् इति प्रत्यये कृते तृतीया विभक्ति द्विवचन विवक्षायां भ्याम् इति प्रत्यये कृते इदानीं सुपि च इति सूत्रम् आगच्छति। सुपि च इति सूत्रं किं करोति? ययादौ सुपि परे सुप्रत्ययः भवेत्, ययादिः भवेत्। ययादिः नाम किं? यै यै इति प्रत्याहारः। पाणिनि माहेश्वरसूत्रेषु प्रत्याहारः। यै प्रत्याहारेषु के वर्णाः अंतर्भवन्ति? शारदा भगिनी, यही प्रत्याहारे के वर्णाः अंतर्भवन्ति? किम् अभवत्? सुब्रह्मण्य महोदय, यही प्रत्याहारे के वर्णाः अंतर्भवन्ति? या वा रा समीचीनम्। अनन्तरं यमानदं कपै कपै कप तत्र यकारः कुत्र स्वीकृतः? अयवरत् या अयवरट् कपै इत्यत्र यातः ई पर्यन्तं। यातः ई पर्यन्तं। तत्र ई वर्णः कुत्र अस्ति? कपै कपै न, जबै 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 पर्यन्तं। सो एवं सर्वे अन्तस्थाः वर्गपञ्चमाः जभै एते वर्णाः जभै इति अस्ति। इदानीं पश्यतु, अत्र रामाभ्याम् इत्यत्र यै वर्णः कः? रामाभ्याम् इत्यत्र भ्या तत्र भकारः अकारः केवलं भ्या न, केवलं भकारः भकारः यै वर्णः। इदानीं ययादौ सुपि परे यै वर्णः अस्ति, सुप् प्रत्ययः अस्ति। ययादौ सुपि परे अतो अङ्गस्य। इदानीं द्वितीयं प्रश्नं पृच्छामि। अतो इत्यस्य कः अर्थः? अतः अङ्गस्य। अतः इत्युक्ते कः अर्थः? अतः इत्युक्ते अकारस्य अङ्गस्य इति वक्तव्यम्। अकारस्य अङ्गस्य। अतो इति किमर्थम् उक्तम्? अत्र महादेवन अतः इत्युक्ते अत्र विशेषतः किं कृतम्? अतः षष्ठी विभक्ति अवर्णस्य इत्यर्थः। अवर्णस्य इति कथं स्वीकृतम्? अतः अवर्णस्य षष्ठी विभक्ति एकवचनं। तत्सर्वं ज्ञातम्। अवर्णस्य इत्येव
किं कथं स्वीकृतम्? अतः सर्वेषु सूत्रेषु अतः इत्युक्ते अवर्णस्य इत्येव कथं तत् स्वीकृतम् इति मम प्रश्नः। अतः इत्युक्ते अवर्णस्य इति कथं स्वीकारः? स एव मम प्रश्नः। शब्दरूपम् इत्थं भवति अत् अतवतः अतम् अतवतः अतः अभ्यामध्य अतः अतः षष्टिविभक्ति तत्र विभक्ति संशयः मम नास्ति। अत्र अतः इत्युक्ते सुजाता भगिनी वक्तुमर्हति वा? अत्र विशेषतः किं कृतम्? अत्र तपरकरणम् अस्ति। तपरस्तत्कालस्य इति सूत्रम् अस्ति किल? महादेवन् महोदय अवगतम्? सुब्रह्मण्य महोदयः अवगतं वा? अतः इत्यत्र तपरकरणम् अस्ति। तपरकरणं तपरस्तत्कालस्य इत्येव स्वीकारः। अतः इत्युक्ते ह्रस्वाकारः अस्ति। अतः आतः इति अस्ति चेत् दीर्घ आकारः एव स्वीक्रियते। एवम् अतः अङ्गस्य इत्युक्ते ह्रस्व अकारस्यैव स्वीकारः। इदानीं ह्रस्व सुपिपरे अतो अङ्गस्य ह्रस्वरूप अङ्गस्य ह्रस्वरूप अकारस्य अङ्गस्य राम इति अङ्गमस्ति। तस्य ह्रस्वान्तत्वमस्ति। अङ्गः ह्रस्वान्तमस्ति, अकारान्तमपि अस्ति। अतः सुपि च इति सूत्रस्य प्रवृत्तिः अत्र अस्ति। ययादि प्रत्ययः अस्ति। अतो अङ्गस्य दीर्घः स्यात्। रामभ्याम् इति स्थिते रामाभ्याम् इति भवति। समीचीनं, सम्यक्। रामाभ्याम्। इदानीम् अग्रिमसूत्रम् अतो भिस ऐस्। अतो भिस ऐस्। इदानीं सम्मर् कालः अस्ति, ग्रीष्मकालः अस्ति। अतः ऐस् रूपेण सूत्रमागतम्। व्याकरण मध्ये अपि एतादृश हास्यं करणीयं, नो चेत् ऐस् सूत्रं किं करोति? ऐस् इत्युक्ते अतो भिस ऐस् पदत्रयमस्ति। अतः भिसः ऐस् इति अस्ति। अङ्गस्य इति स्वीक्रियते। सप्तमाध्यायस्य प्रथमपादस्य सूत्रम् अकारान्तात् अङ्गात् भिसः ऐस् स्यात्। इदानीं सूत्रं किम् अस्माभिः रामाभिस् इति अस्ति। इदानीं तृतीया विभक्तौ बहुवचन विवक्षायां सुऔजस् अमौषस् ताभ्यां भिस् भिस् इति अस्ति प्रत्ययः। रामाभिस् इति स्थिते इदानीम् अतो भिस ऐस् इति अस्ति। यदि भिस् अस्ति ऐस् करोतु इति अनेकाल्त्वात् सर्वादेशः। इदानीम् अस्माभिः अनेकाल्त्वात् सर्वादेशः इति अस्ति। तस्य तात्पर्यं कोऽपि वक्तुमर्हति वा? अनेकाल् इत्युक्ते किम्? प्रथमं पदशः अर्थं ज्ञास्यामः। अनेक अल्वर्णाः। एकस्मात् अधिकाः वर्णाः। एकवर्णेभ्यः अधिकः भवेत्। अनेकाल् स एव अनेकाल् इति उच्यते। अनेकाल्त्वात्। इदानीम् अनेकाल्त्वात् इति कस्य अत्र निर्देशः? अनेकाल् कुत्र अस्ति? ऐस् इत्यत्रापि अनेकाल्त्वम् अस्ति।
भिस् भिस् इत्यत्रापि अनेकाल्त्वम् अस्ति। आदेशे अनेकाल् आदेशे अनेकाल् स्थानिनः अपि स्थानि मध्ये अपि अनेकाल्त्वम् अस्ति। इदानीं पश्यतु भिस् इत्यत्रापि अनेकाल्त्वात् सर्वादेशः इत्युक्ते स्थानि अनेकाल् अस्ति। कदाचित् दूरदर्शनस्य ध्वनिः आगच्छन् अस्ति। ओ दूरदर्शनस्य कस्य इति दूरदर्शनस्य कस्य धारावाहिन्याः ध्वनिः एव अधिकं श्रूयते। दूरदर्शनम् इदानीं श्रूयते वा न? सम्यक् श्रूयते। इदानीं भिस् इत्यत्र अनेकाल्त्वात् सर्वादेशः इति उक्तम्। तत्र भिस् इत्यत्र अनेकाल्त्वम् अस्ति यतोहि भ इ स् इति वर्णत्रयं तत्र भवति। स्थानिनि वर्णत्रयम् अस्ति। ऐस् इत्यत्र यः कोऽपि वर्णः ऐस् इत्यत्रापि वर्णद्वयम् अस्ति। इदानीम् आदेशः कुत्र करणीयः? अन्तिमवर्णस्य इदानीं पश्यन्तु तत्र परिभाषासूत्रं विद्यते। अनेकाल्शित् सर्वस्य इति अस्माभिः अधीतं प्रायः। अनेकाल्शित् सर्वस्य इति अत्सन्धिप्रकरणे वा कुत्र अधीतं तत् विस्मृतवान्, अहमपि विस्मृतवान्। तत्र आदेः परस्य निच्च अनेकाल्शित् सर्वस्य इत्यादि सर्वत्र विभाषा गोः अनेकाल्शित् सर्वस्य इति आगतम्। तत्र इदानीम् अत्र अनेकाल् अस्ति। अनेकाल्त्वात् अनेकाल्शित् सर्वस्य यदा अनेकाल्यः आदेशः यदि शित् आदेशः अस्ति चेत् सः सर्वस्य षष्ठीनिर्दिष्टस्य स्थाने भवति। भिसः इति षष्ठी अस्ति। अतः भिसः षष्ठी विभक्ति एकवचनं। भिसः इति षष्ठी विभक्ति एकवचनम् अस्ति। अनेकाल्त्वम् अस्ति। इदानीं सर्वस्य स्थाने आदेशः करणीयः इति केन सूत्रेण? अनेकाल्शित् सर्वस्य। कृपया अनेकाल्शित् सर्वस्य इति सूत्रस्य अर्थं कृपया एकवारं पश्यतु। तत्र अत्सन्धिप्रकरणे सर्वत्र विभाषा गोः इत्यनन्तरम् अस्ति। अनेकाल्यः आदेशः शिच्च यः आदेशः सः सर्वस्य षष्ठीनिर्दिष्टस्य स्थाने स्यात्। इदानीम् आदेशः ऐस् इति अनेकाल् अस्ति। अनेकाल्त्वात् सर्वादेशः। इदानीं भिसः स्थाने किं भवति? ऐस् आदेशः भवति। रामा भिस्, द होल् भिस् गेट्स् रिप्लेस्ड् बै ऐस्। एवं राम ऐस् इति भवति। इदानीं किम् आगच्छति? रामैस् इति वृद्धिरेचि इति वृद्धिसन्धिः भवति। रामैस् इति भवति। तदनन्तरं ससजुषोरुः इत्यनेन ऋत्वं भवति। ऋत्वे कृते उत्वस्य लोपः रामैर् इति भवति। तदनन्तरं खरवसानयोर्विसर्जनीयः इति रामैः इति रूपस्य निष्पत्तिः। एवं अत्र अनेकाल्त्वात् सर्वादेशः इति अत्र अनेकाल्शित् सर्वस्य इत्यत्र प्रायः लघुकौमुद्यां वृत्तिः नास्ति, परन्तु मम स्लैड् मध्ये आसीत्। अनेकाल्यः आदेशः शिच्च यः आदेशः सः सर्वस्य षष्ठीनिर्दिष्टस्य स्थाने स्यात् इति।
इदानीम् अवगतं वा सर्वैः? जी, पुनः एकवारं जी। पुनः एकवारं वक्तव्यं। हा अत्र अनेकाल् सर्वस्य इति आदेशः अनेकाल् भवेत्। परन्तु तदेव सूत्रे अनेकाल् तद् न आदेशः अनेकाल् भवेत्, न तु स्थानी। तर्हि अत्र ऐसेव आदेशः किल? ऐसेव आदेशः, ऐसेव आदेशः आदेशः तदपि अनेकाल् अपि भवति, अनन्तरं शकारस्य इत् भवेत्। हा तत् अनेकाल् यः आदेशः शिच्च यः आदेशः अनेकाल् वा भवेत् शित् वा भवेत्, सर्वस्य स्थाने भवति। शित् इत्यत्र इदं शब्दस्य इदम इष् अष्टाभ्य औष् इत्यादि अग्रे आगच्छति। इदानीम् इदम अत्र किमपि तस्य कार्यं नास्ति, अत्र किमपि कार्यं नास्ति। अस्तु, केवलम् अनेकाल् अस्ति, आदेशः अनेकाल् अस्ति, तत्र विस् इति स्थाने सम्पूर्णम् ऐस् भवति। सम्पूर्णम् ऐस् भवति। अग्रिमसूत्रं ङेर्यः। समयं किं तत् 29 अभवत्। अस्तु, ङेर्यः इत्यनन्तरं स्थानिवत् प्रकरणं किमपि अस्ति। कक्षायां स्थानिवत् इति प्रकरणम् अस्माभिः द्रष्टव्यम्। अस्तु, पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्च ज्ञानजं भिन्नं तस्मै पाणिनये नमः। नत्वा सरस्वतीं देवीं शुद्धां पुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं। धन्यवादाः। शुभरात्रि सर्वेभ्यः। राम राम राम। पृच्छतु। इदानीम् आदेशः एतत् ऐस् इति एकः एव आदेशः अनेकाल् आदेशः अस्ति वा, नो चेत् एचो ऐवायावः इति सूत्रे अपि सर्वे आदेशाः अपि अनेकालः एव किल? तदपि अनेकाल् एव। तत्रापि एतत् समीचीनं। तत्र अस्माभिः उत्सर्ग अपवाद न्यायः अस्माभिः स्वीकर्तव्यः। एकवारम् उक्तम् एतस्मिन् विषये। उक्तं तदेव पुनः तत् चार्ट् मम समीपे इदानीं नास्ति। चार्ट् दर्शयित्वा तदापि मम संशयः आसीत् एतत् पूर्वमेव अनेकाल् यदा भवति तद् पुनः वदामि। तस्य विषये अग्रिमकक्षायां प्रथमं तदेव उक्त्वा प्रारम्भं करोमि। आदेशाः अनेकाल् आदेशाः सन्ति किल? अनेकाल् आदेशाः बहवः सन्ति। धातुषु अपि तत्र धातुप्रत्ययेषु अपि बहवः सन्ति। तद्धितप्रत्ययेषु बहवः अनेकाल् आदेशाः सन्ति। कुत्र कुत्र किं किं करणीयम् इति पश्यामः। महोदय, मम एकः सन्देहः। पृच्छतु। पाणिनिः प्रथमा विभक्तौ द्विवचने औ इति प्रत्ययः दत्तवान्। द्वितीया विभक्तौ द्विवचने औ इति दत्तम्। अस्तु। इतः सह अस्ति। औ इति उच्यते चेत् कार्यसिद्धिः भवति। द्वितीया विभक्तौ अपि द्विवचने। किमर्थम् एकस्मिन् प्रथमा विभक्तौ औ इति उक्तवान्, द्वितीया विभक्तौ औ इति उक्तवान्? तत्र कारणं
अत्र सुडनपुंसकस्य इति सूत्रं विद्यते। किं सूत्रं? सुडनपुंसकस्य इति सूत्रं विद्यते। सुट् अनपुंसकस्य इति तस्य छेदः। सुट् इत्युक्ते प्रत्याहारः। सुट् इत्युक्ते प्रत्याहारः। सुट् इत्युक्ते सुप्रत्ययः आरभ्यते। कुतः आरभ्यते? सु औ जस्। अम् औट् इति अस्ति किल? हा, सु आरभ्य औट् पर्यन्तम् इति स्वीक्रियते सुट् इति। तत्र सुट् अनपुंसकस्य किमपि संज्ञा सः अनन्तरं ददाति। एते तत्र पञ्चप्रत्ययानां कृते किमपि संज्ञान्तरं दत्वा किमपि कार्यान्तरं सः करोति नपुंसकलिङ्गे। अतः तस्य औट् इति तकारः आवश्यकम्। सुट् इति प्रत्याहारः सुट् इति प्रत्याहारः न तु माहेश्वरसूत्र अन्तर्गतप्रत्याहारः, परन्तु अत्रैव सुप्रत्ययेषु 21 सुप्रत्ययेषु सुट् इति व्यवहारः अस्ति। सुडनपुंसकस्य इति सूत्रं विद्यते। सुट् इति तदा एव व्यवहर्तुं शक्यते यदि टकारः अस्ति औट् इत्यत्र। तत्र पञ्चप्रत्ययानां स्वीकारं कृत्वा पञ्चप्रत्ययान् स्वीकृत्य पाणिनिः किमपि कार्यान्तरं कर्तुम् इच्छति नपुंसकलिङ्गेषु शब्देषु। तद् अग्रे उच्यते, अवश्यं तत् सूत्रम् आगच्छति। सुडनपुंसकस्य इति नपुंसकलिङ्गप्रकरणे आगच्छति। अतः औट् इति प्रत्याहारः आवश्यकः। यद्यपि पुल्लिङ्गे औ इत्यनेनैव इष्टसिद्धिः भवति, तथापि नपुंसकलिङ्गे अस्माकं किमपि कार्यान्तरार्थम् अस्माभिः औट् इत्यत्र टकारः अपेक्षितः। अतः समानार्थं सः औट् इत्येव स्वीकृतवान्। अस्तु, सर्वे इदानीं 10 निमेषम् अन्तिमसमये अहं प्रश्नार्थमेव तत्र रिजर्व् करोमि। यतोहि इदानीं सर्वे छात्राः प्रश्नान् पृच्छन्ति। अहम् अतीव सन्तुष्टः अस्मि। इत्युक्ते प्रश्नाः पृच्छन्ति चेत् अवगतं, पाठस्य अवगमनम् भवति इति मम निर्णयः अस्ति। अस्तु, शुभरात्रि। धन्यवादः। धन्यवादः।